शुष्णं नियानं हरयः सुपर्णा अपो वसाना दिवमुत्पतन्ति। त आववृत्रन्सदनादृतस्यादिद्घृतेन पृथिवीं युज्यते। 12 प्रधयश्चक्रमेकं त्रीणि लभ्यानि कबुतश्चिकेत। तस्मिन् साकं त्रिशतान सङ्गमोऽर्पिताः षष्ट्यन्न चलाचलासाः। यस्ते स्तनः सुसयो यो भूर्येण विश्वा पुष्यसि वार्याणि। यो रत्नधावसु विद्यः सुतत्रः सरस्वति तमिह धातवेकः। यज्ञेन यज्ञमायजन्त देवास्तानि धर्माणि प्रथमान्यासन्। ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। समानमेतदुदकमुच्चैत्यवचाभिः भूमिं पर्जन्याजिन्वन्ति दिवं जिन्वन्त्यग्नयाः। दिव्यं सुपर्णं वायसं बृहन्तमपां गर्भं दर्शतमोषधीनाम्। अभिपतो वृष्टिभिस्तर्पयन्तं सरस्वन्तमवसेजोहवीमि। कया शुभासवगतः सनीलासमान्या मरुतः संनिविक्षुः। कया मती कुतयेताः सजेतेऽर्चन्ति सुष्मं वृषणो वसूया। कस्य ब्रह्माणि चतुषुर्युवानः को अध्वरे मरुताववर्त। श्येनाङ्गे भद्रजतो अन्तरिक्षे केन महामनसारीरमाम। कुतस्तमिन्द्रमाहीनः सन्नेको यासि सत्पते किं च युत्था। संवृक्षसे समराणः सुबाणैर्वोचे स्तन्नो हरिभो यत्ते अस्मे। ब्रह्माणि मे मतयः संसुतासः सुष्मयत्य प्रभृतो मे अद्रीः। आशासते प्रतिहर्यन्त्युक्थे माहरीवहतस्तानो अच्छ। अतो भजमन्तरेभिर्युजानाः स्वक्षत्रेभिस्तन्वा अशुम्भमानाः। महोभिरेताम् उपयुज्महेन्द्रस्वधामर्हिणो बभूथ। वा अस्यावो मरुतस्वधासीद्यन्मामेकं समधत्ता हि गत्ये। अहं यो उग्रस्तविषस्तु विष्मान् विश्वस्य शत्रोरणामं वधस्मैः। भूरि चकर्थयुज्येभिरस्मे समानेभिर्वृषभपंस्येभिः। भूरि कृणवामासभिष्टेन्द्रकृत्वा मरुतो यद्वसाम। वधीं वृत्रं मारुतयन्द्रियेण स्वेन भामेन च विषो बभूवान्। अहमेतामनवे विश्वश्चन्द्रासुगा अपश्च करवज्रबाहुः। अनुत्तमाते मघवन्न किर्णुनत्वावाहङ्गस्ति देवता विधानः। न जायमानो न स तेन जातो जानी करिष्यामि प्रवृद्ध। एकस्य जन्मे विद्वा अस्तो जोजानुदधृष्वान् कृणवै मनीषा। अहं ह्यो उग्रो मारुतो विधानो यानिच्छपमिन्द्रयजीशयेषाम्। अमन्दन्मामरुतस्तोमो अत्र जन्मेन रश्वत्यं ब्रह्म चक्र। इन्द्राय विष्णे सुमखाय मह्यं सख्ये सखायस्तन्वे तनूभिः। ये वेदेते प्रतिमारोचमाना अनेद्यस्रवजेषो दधानाः। सञ्चक्ष्यामरुतश्चन्द्रवन्ना अच्छान्तमे शरयाधा नूनम्। कोन्वत्र मरुतो मामहे वप्रयातनसखीं सखायः। मन्मानिचित्रा अभिवादयन्त येषां भूतनवेदामरुतानाम्। आजद्दुवस्याद्रुवसेन कारुरस्मान् चक्रे मान्यस्य मेधा। ओर्वर्तमरुतो विप्रमच्छेमा ब्रह्माणि चरितावो अर्चत्। एवस्तोमो मरुतयङ्गीर्मान्दार्यस्य मान्यस्य कारोः। एषायासीष्ट तन्वे वयां विद्यामेषं वृजनं जीरदानुम्। भद्रं नो अपि वादय मनाः। हरिः ॐ। तन्वोचामरभसाय जन्मने पूर्वं महित्वं वृषभस्य केतवे। वैधे वयामन्मरुतस्तु विश्वनो युधेव शक्रास्तविषाणि कर्तर। नित्यं न सूनुं मधुबिभ्रतमुपक्रीडन्ति क्रीडा विदधेषु घृष्वयः। नक्षन्ति रुद्रा अवसानमस्विनं न वर्धन्ति स्वतपसोऽहविष्कृतम्। यस्मा भूमासो अमृता अरासतरायस्पोषं च हविषा ददाशुषे। उक्षन्त्यस्मै मरुतो हिताजीव पुरूरजांसि पयसा मयो भुवाः। आये रजांसि तवीषीभिरव्यतप्रभजे वासस्वयतासो अध्रजन्। भयं ते विश्वा भुवनानि हर्म्या चित्रो भोजामप्रयता सृष्टिषु। यत्तेषयामानदयन्त पर्वतान् दिवो वा पृष्ठं नर्या अचुच्यवुः। विश्वो वो अज्मन् भयते वनस्पतिरधीयन्तीव प्रजिहीतवोषधिः। यूयन्न उग्रामरुतस्सु चेतुनारिष्टग्रामाः सुमतिं पिबर्तन। यत्रा बोधिद्यद्रदधिक्रविर्दधीरणादीपश्वः बर्हणाः। प्रस्कम्भदेष्णानभ्रराधसोलादृणासो विदधेषु सुष्टूताः। अर्चं त्यर्कं मदिरस्य पीतये विदुर्वीरस्य प्रथमानि पौंस्याः। शतभूजिभृस्तमभिष्कृते रघात् पूर्भिरक्षता मरुतोऽयमावत। जनं यमुग्रास्तपसो विरप्सिनः पाथना संसास्तनयस्य पुष्टिषु। विश्वानि भद्रामारुतो रथेषु वो मिथस्पृध्येव तविषाण्याहीता। अंसेष्वामप्रपथेषु खादयोक्षो वश्चक्रा समया विवावृते। भूरीनि भद्रानर्येषु बाहुषु वक्षस्सु रुक्मारभसासो अञ्जयाः। हंसेष्वेताः पविषक्षुरा अधिपयो न पक्षान्यनुश्रियोधिरे। महान्तो मह्ना विद्भो विभूतयो दूरे दृशो ये दिव्यादिभस्त्रिभिः। मन्द्रास्सु जिह्वास्वरीतारासभिः सम्मिश्ला इन्द्रे मरुतः परिष्टुभाः। तद्वस्तु जाता मरुतो महित्वनं दीर्घं वो दात्रमदीतेरिवं व्रतम्। इन्द्रश्च नत्यज सा विक्रूणादितज्जनाय यस्मै सुकृते अराध्वम्। तद्वो जाभित्वं मारुतः परे युगे पुरो गच्छंसममृता सावत। अयाधियामनवे सृष्टिमाव्याशाकं नरो दंसनैराजीकित्रिरे। येन दीर्घं मारुतसूरवामयुष्माकेन परीण साधुरासः। आयत्तदनन् वृजने जनासयेभिर्यज्ञेभिस्तदभीष्टिमस्याम्। एष वस्तोमो मरुतयियङ्गीर्मान्धार्यस्य मान्यस्य कारोः। एषायासीष्टतन्वे भजां विद्यामेषं वृजनं जीरदानम्। सहस्रं तयिन्द्रोदयो नः सहस्रमिषो हरिवो गोत्तमाः। सहस्रं राजो मादयध्यै सहस्रण उपनो यन्तु वाजाः। आनो वोभिर्मरुतो यान्त्वच्छाज्येष्ठेभिर्वा बृहद्दिवैः सुमायाः। अथ यदेषां नियुतः परमाः समुद्रस्य चिद्धनयं तपारे। यम्यक्षयेषु सुधीता घृताचीहिरण्यनिर्निकुपरानवृष्टिः। गुहाचरन्ती मनुषो न योषा सभावजीविदत्ये वसंवाव्य। परा शुभ्रा अयासो यव्यासाधारण्येव मरुतो मिमिक्षुः। नरोदसी अपनुदन्त घोरा जुषन्त वृधं सख्याय देवाः। जोषद्यदीमसुर्या सचध्यै विषितस्तुका रोदसी नृमणाः। आसूर्येव विदधो रथं गात्वेषप्रतीका नभसो नेत्या। आस्थापयन्त युवतिं युवानः शुभे निमिश्रां विदधेषु पज्राम्। अर्को यद्वो मरुतो हविष्मान् गायद्गाधं सुतसोमोदुपश्यन्। ऋतं विभग्निमज्ञो जयेषां मरुतां महिमा सद्यो अस्ति। स जायधीं वृषमणा अहं यस्थिराजिज्जनीर्वहते सुभागाः। पान्ति मित्रावरुणावपद्याच्च जतरीमर्यमो अप्रशस्तान्। उदच्च वन्दे अच्युता ध्रुवाणि वा हृदयीं मरुतो दातिवारः। न हि नुवो मरुतो अन्त्यस्मे आरात्ताजिच्चवसो अन्तमापुः। ते धृष्णुना शवसासु सुवांसो नो न द्वेषो धिषदा परिष्टुः। वयमद्येन्द्रस्य प्रेष्ठा वयं स्ववोचेमहि समर्ये। वयं पुरामही च नो अनुद्यून्तन्नर्भुक्षा नरामनुष्यात्। एष वस्तोमो मरुतजिजङ्गीर्माहं दार्गस्य मान्यस्य कारोः। येषायासीष्टतन्वे भजां विद्यामेषं वृजनं जीरदानुम्। यज्ञायज्ञावः समनादो दुर्वनिर्धियं धियं वो देवयावूदधिध्वे। आवोर्वाचः सुविदाय रोदस्योर्महेव वृत्त्यामवासे सुवृत्तिभिः। मौरासो नये स्वजास्वतपसयिषं स्वरभिजायं तधूतयः। सहस्रियासो अपान्नोर्मय आसागावो वन्द्याः सोनोक्षणाः। सोमासो नये सुदास्तृप्तां स वो हृत्सु पीतासो दुपसो नासते। ऐषामंसेषु हस्तेषु खादिश्च कृतिश्च सन्दधे। अवस्वयुक्ता दिवावृथाय कषयाचोदरत्मना। अरेण वस्तु विजाता आचच्यवदृढानि जन्मरुतो भ्राजदृष्टयः। कोभान्तर्मरुतऋष्टिविद्युतो नेजदित्मनाहन्वेव जिह्वया। धन्वच्युत इषान्नयामाधिपुरुप्रेषा अहन्यो नैतसः। क्वास्विदस्य रजसो महस्मरं क्वावरं मरुतो यस्मिन्नायय। यस्यावयसविदुरेव संगीतं व्यद्रीणापदधत्वेषवन्नवम्। सातिर्नवो भवती स्वर्वती त्वेषा विपाका मरुतः पिपिष्वती। भद्रावो राजिः प्रीणतो न दक्षिणा पृथुज्वयी असुर्ये भजञ्जति। प्रतिष्ठो भन्ति सिन्धवः पविभ्यो यदभ्रियां वाचमुदीरयन्ति। अवस्मयन्त विद्युतः पृथिव्यां यदि घृतं मरुतः प्रश्नुवन्ति। अशूतवृष्णिर्महतेरणायत्वेषमयासां मरुतामनीकम्। ते सप्सरासो जनयन्ता भमादित्सुधामीषिरां पर्यवस्यन्। एष वस्तोमो मरुतयङ्गीर्माहन्धार्यस्य मान्यस्य कारोः। एषायासीष्टतन्वे भजां विद्यामेषं वृजनं जीरदानुम्। महश्चित्तमिन्द्रयतयेतान् महश्चेतसित्यजसोऽवरूता। नो वेधो मरुतां चिकित्वान् सुम्नावनुष्वतमहि प्रेष्ठा। अयुज्रन्न इन्द्रविश्वकृष्टेर्विधानासो निष्षिधो मध्यत्रा। मरुतां रक्षतिर्घासमाना स्वर्मेघस्य प्रधनस्य साकौ। अं यक्षात इन्द्रऋष्टिरस्मे सनेम्यभ्वं मरुतो जुनन्ति। अग्निश्चिद्धिष्मातसेषु सुक्वानापो न द्वीपम् दधति प्रजांसि। त्वं तु न इन्द्रतं रयिं दावोजिष्ठया दक्षिणयेव रातिम्। स्तुतश्च यास्ते च करन्त वायोस्तनन्न मध्वः पीपयन्त वाजैः। त्वे राय इन्द्रतोशतमाः प्रणेतारः कस्य जिहृतायोः। येषु नो मरुतो मृळयन्तु ये स्मा पुरागातूयन्तीव देवाः। प्रतिप्रयाहीन्द्रमीनुषो नृन्महः पार्थिवे सदने यतस्व। अथ यदेषाम् ऋषबुध्नासयेतास्तीर्थेनार्यः पौंस्यानि तस्थुः। प्रतिघोराणामेतानामयासाम् मरुताम् शृण्वागतामुपब्धिः। ये मत्यम् वृतनायन्तमोमैर्नामानन्न पतयन्त सर्गैः। त्वम् मानेभ्य इन्द्र विश्वजन्यारदा मरुद्भिः सुरुधो गो अग्राः। स्तवानेभिस्तवसे देवदेवैर्विद्यामेषम् वृजनम् धीरदानुम्। न नूनमस्ति नो स्वः कस्तद्वेदयदद्भूतम्। अन्यस्य चित्तमभितं चरेण्यमुताधीतम् विनश्यति। किन्न इन्द्रजिघांससि भ्रातरो मरुतस्तव। येभिः कल्पस्व साधिजामानः समरणेव धीः। किन्ना भ्रातरगस्य सखा सन्नति मन्यसे। विद्माहि ते यथा मनोऽस्मभ्यमिन्न दित्ससि। अरम् कृण्वन्तु वेदिम् समग्निमिन्धताम् पुरः। तत्रामृतस्य वेदनम् यज्ञम् ते जनवामहै। तुरीषुषे वसुपते वसूनाम् त्वम् मित्राणाहम् मित्रपते धेष्ठाः। इन्द्रत्वम् मरुद्भिः संवधस्वाधप्रासानऋतुता हवींषि। प्रतीपजेन नमसाहमेमि सूक्तेन भिक्षे सुमतिम् पुराणाम्। राणदा मरुतो वेद्याभिर्निहेलो धत्त विमोचध्वमस्वान्। एषमस्तोमो मरुतो नमस्वान् हृदा मनसाधायि देवाः। उपेमाया तमनसा जुषाणा यूयम् ज्येष्ठा नमस यद्वृधासाः। स्तुतासो नो मरुतो मृळयन्तु तस्तुतो मघवा सम्भविष्टः। ऊर्ध्वानस्तन्तु भूम्यावनान्यः विश्वा मरुतो जिगीषा। अस्मादहन्त विषादीषमान इन्द्राद्भिया मरुतो रेजमानः। युष्मभ्यम् हव्यानि सीतान्यासन्तान्यारे च कृमा मृणतानः। तेन मानासश्चितयन्तपुस्राव्योष्टिषवसासस्वदीनाम्। स नो मरुद्भिर्वृषभस्रवोधामुग्रमुग्रेभिस्तवीरः सहोदाः। तुम्बाहीन्द्रसहीयसोऽन्वेन्भवा मरुद्भिरवजातहेलाः। सुप्रकेतेभिः सासयर्दधानो विद्यामेषम् वृजनम् जीरदानुम्। चित्रोऽस्तु यामश्चित्रभूतिसूदानवः मरुतो अहीभानवः। आरे सावस्तुदानवो मरुतरिञ्जति सरुः। आरे अस्मायमस्यथ तृणस्कन्दस्य नविषः परिरङ्गसुदानवः। ऊर्ध्वान्नः कर्तजीवसे गायत्सामनभन्या अन्यथा वेरब्जामदद्वा वृधानम् सर्वत्। गावो धेनवो बर्हिष्यदब्धा आयत्सद्मानम् दिव्यम् विवासान्। अर्चदृढा वृढभिस्वेदु हव्यैर्मृगो नास्नो अधियज्जुगुर्यात्। प्रमन्दयर्मनाङ्गोर्तहोता भरदेवर्यो विशुराय जत्रः। नक्षद्धोता परिसद्ममिदायन् भरद्गर्भमा सरदः पृथिव्याः। क्रन्ददस्वो न यमानो रुमद्गौरन्तर्धूतो न रोदसी जलद्वाक्। कर्माषतरास्मै प्रचौत्राणि देवयन्तो भरन्ते। जुजोषदिन्द्रो दस्मवर्चा नासत्येव सुज्ञो रथेष्ठाः। तमुष्टिहीन्द्रं यो हसत्वायः शूरो मघवायो रथेष्ठाः। प्रतीतश्चिज्योधीयान्वृषन्वान्वृषश्चित्रमसो विहन्ता। प्रयदिच्छामहिना नृभ्यो अस्चरं रोदसी कक्ष्ये एनास्मै। संविव्य इन्द्रो वृजनन्न भूमा भक्तः स्वधावानोपसमीपद्याम्। समत्सत्त्वा शूरसदामूराणं प्रपचिन्दमं परितं सजध्यै। सजोषस इन्द्रं मदे क्षोणीः सूरिञ्चिद्ये अनुपदन्ति वाजैः। ये पाहि ते संसवना समुद्र आपो यत्त आसुमदन्ति देवीः। विश्वा ते अनुजोष्या भूद्गौ सूरीश्चिद्यति धिषावेषि जनान्। असामयथा सुषकाय येन स्वभिष्टयो नरान्न संशैः। असद्यथा न इन्द्रो वन्दनेष्ठास्तुरो न कर्म नयमानभुक्था। विस्पर्धसो नरान्न संशैरस्माकासदिन्द्रो वज्रहस्तः। मित्रायुवो न पूर्पतिं सुषिष्टौ मध्यायुवमुपशिक्षन्ति यज्ञैः। यज्ञो हिष्मेन्द्रं कश्चिदृन्धन् दुहुराणश्चिन्मनसा परियन्। तीर्थेनाच्छादादृशानमोको दीर्घो न सिद्धमाकृणोत्यध्वा। मोषून इन्द्रात्र वृत्सुदेवैरस्ति हिष्मादयसुष्मिन्नभयाः। महश्चिद्यस्य वीरुषो यव्या हविष्मातो मरुतो मन्तदेगीः। एषस्तोम इन्द्रतुभ्यमस्मे एतेन गातुं हरिवो विदो नः। आनो सुविदाय देव विद्यामेषं वृजनं जीरदानुम्। त्वं राजेन्द्रये च देव रक्षावेन् पाह्यसुरत्तमस्मान्। त्वं सत्त्वजर्मघवानस्तरुत्रस्त्वं सत्योपसमानः सहोदाः। धनोऽपि स इन्द्रवृद्धवाजः सप्त यत्पुरः शर्मसारधीर्धर्। अनपद्यार्नायुमे वृत्रं पुरुकुत्साजरुन्धीः। अजावृत इन्द्रशूरपत्नीर्याश्च येभिः पुरुहूतनूनम्। रक्षो अग्निमसुषं तूर्वयानं सिंहो न दमे अपां शिवस्तोः। शेषन्नुत इन्द्रतस्मिन् यो नौ प्रशस्तये पवीरवस्य मह्ना। विरन्नांस्य भयद्युधागास्तिष्ठद्धरी धृषदा पृष्ठवाजान्। वह कुत्समिन्द्रयस्मिन् चागं स्यूमन्यो विद्रावादस्या स्वाहा। प्रसूरश्चक्रं बृहदादधीकेभिस्पृधो यासि षड्वज्रबाहुः। सघन्वान्द्रमित्रेरूपं चोदप्रवृद्धो हरिवो अदासून्। प्रजे पश्यन्नर्यमनं स जायोस्त्वया सूर्तावहमाना अपत्यम्। प्रवत्कविरिन्द्रार्कसाधौ क्षां दासायो बर्हणीयः। करतिस्रो मघवादानुचित्रा विदुर्योने कुजवाजं मृधिश्रेत्। सनातात इन्द्रणव्यागुस्सहो न भूवीरणाय पूर्वीः। धिनत्पुरो न भिदो अदेवीर्नमो वधदेवस्य पीयोः। बन्धुनीरिन्द्रधुनीपदीर्णोरवसीयानश्रवन्तीः। प्रयत्समुद्रवती गुरुवर्षी पारया दुर्वसंयतुं स्वस्ति। त्वमस्माकमिन्द्रविश्वधस्य अभृगतमो नरान् नृपाता। सर्वो विश्वासां स्मृधां स होता विद्यामेषं वृजनं जीवदानुम्। मत्स्यवायिते महः पात्रस्येव हरिवो मत्सरो मदाः। वृषाते वृष्मयेन्दुर्भाजी सहस्रसातमः। आनस्ते गन्तुमत्सरो वृषामदो वरेण्यः। सहावाङ् इन्द्रसानसि प्रेतनाशालमत्यः। त्वं हि शूरः सनिता चोदयो मनुषो रथम्। सहावान्दस्योपव्रतमूढः पात्रं न शोचिषा। मुषाय सूर्यं कवे चक्रमीशान ओजसा। वह शुष्णाय वधं कुत्सं वातस्याश्वैः। सृष्विन्दमोहिते मदो द्युम्निन्दमबुधक्रतुः। वृत्रघ्नावरिवो विदामं श्रेष्ठा अश्वसादमः। यथा पूर्वेभ्यो जरितभ्य इन्द्रवय इवापो न दृश्यते बभूथ। कामनुत्वा विविधं जोहवीमि विद्यामेनं वृजनं जीवदानम्। मत्सि नोमस्य जिष्टय इन्द्रमिन्दो वृषावीश। वृथायमान इन्वसि शत्रुमन्दिनविन्दसि। तस्मिन्नामे स जागिरो यजेकश्चर्षणीनाम्। अनस्वधायमुप्यते यमन्नचक्रीषद्वृषा। यस्य विश्वानि हस्तयोः पञ्चक्षितीनां वसु। स्वासयस्वयो अस्मद्दिव्ये वासनद्भिः। असन्वन्तं समञ्जहि दूना संयो न धेमयाः। अस्मभ्यमस्य वेदनं दद्धि सूरिश्चिदोहते। आवोगस्य द्विवर्गसोऽर्केषु सानुषगसत्। आजाविन्दस्येन्दो प्रावो वाजेषु वाजिनम्। यथा पूर्वेभ्यो जरितृभ्य इन्द्रमय जिवापो न दृश्यते बभूथ। कामनुत्वा निविदं जोहवीमि विद्यामेनं वृजनं जीरदानुम्। आचर्षणिप्रावृषभोजनानां राजा कृष्टीनां पुरुहूत इन्द्राः। सुदस्रवस्यन्नवसोपमद्रिद्युक्ता हरिवृषणायाह्यर्वाङ्। एते वृषणो वृषभास इन्द्रब्रह्मयुजो वृषरथासो अस्माः। आतिष्ठतेभिराजाह्यर्वाङ् त्वा सुतयन्द्रसोमे। आतिष्ठरथं वृषणं वृषाते सुतः परिषिक्ता मधूनि। युक्ता वृषभ्यां वृषभक्षिणीनां हरिभ्यां याहि प्रपतोपमद्रिक्। अयं यज्ञो देहे वया अयं विजेधजिमा ब्रह्माण्ययमिन्द्रसोमाः। शीर्णं बर्हिरादुसरग्नप्रयाहि पिबाहिरद्य विमूचाहरीह। ओ दृष्टोद इन्द्रया ह्यर्वामुपब्रह्माणि मान्यस्य कारोः। विद्यावस्तोरवसा गृह्णन्तो विद्यामेषं वृजनं जीरदानुम्। यद्धस्यात इन्द्रसृष्टिरस्ति यया बभूथ जरितृभ्य भूति। मानः कामं महयन्तमाधग्विश्वाते अस्यां पर्याप आयोः। न घाराजेन्द्राजभन्नो जानुस्वसारागृणवन्तयोनौ। आपस्थितस्मै सुदुःखा अवेषङ्गमन्न इन्द्रः सख्यावयश्च। जेतानिभिरिन्द्रः पृत्सुसूरश्रोताहवन्नाधमानस्य कारोः। प्रभर्तारथं दाशुषागुपाकबुद्ध्यन्तागिरोगति जत्मनाभूत्। एवानिभिरिन्द्रः शुश्रवस्याः प्रखादः पृक्षो अभिमित्रिणोऽभूत्। समर्ययिषस्तवते विवादिसत्रा करो यजमानस्य संसाः। वयाः वयं मघवन्निन्द्रशत्रूनभिष्यामहतो मन्यमानान्। त्वं भ्राता त्वमो नो वृधे भूर्विद्याभेदं विजनं जीरदानम्। पूर्वीरहं शरदः शस्रमाना दोषावस्तोरुषसो जरयन्तीः। विनातिश्रियं जरिमा तनू नामप्यूरपत्नीर्वृषणो जगम्युः। ये चिद्धिपूर्वऋतसापासन् साकं देवेभिरवदन् कृतानि। ते चिदवासन्नह्यन्तमापस्तमूनपत्नीर्वृषभिर्जगम्युः। न मृडाश्रान्तं यतवन्ति देवा विश्वायुस्पृधो अभ्यस्नवाव। जयावे तत्र सुनीधमाजं यत्संयञ्चामिथुनामभ्यजाव। रथस्य मारुधरः काम आगन्निह आजातो अमुतः कुतश्चित्। लोपामुद्रा वृषणन्नीरीणातिधीरमधीराधयति श्वसन्तम्। इमन्न सोममन्तितो हृत्सु पीतमुपब्रुवे। यत्सीमाकश्च कृमा तत्सुनृतपुलुकामोहिमत्याः। अगस्त्यः खनमानः खनित्रैः प्रजामपत्यम् बलमिच्छमानः। उभौ वर्णावृषिरुग्रः पूगोषसत्या देवेष्वाशिषो जगाम। युगो रजांसि सुयमासो अश्वारथो यद्वाम् पर्यर्णांसि दीयत्। हिरण्यया वाम् पवयः पृषा जन्मध्वः पिबन्ता उषसः चेते। युवमत्रयेव यद्विपत्मनो नर्यस्य प्रयज्योः। स्वसा यद्वाम् विश्वगूर्ति भरादिवाजायेट्टे मधुपाभिषे च। युवम् पय उश्रियायामधत्तम् पक्वमामायामपूर्व्यम् गोः। अन्तर्यद्वनिनो वामृधत्सु वारो न सुचर्यजते हविष्मान्। इमम् घर्मम् मधुमन्तमत्र देवो न क्षोदो वृणीतमेषे। तद्वान्नरावस्विनापस्वयिष्टिरथ्येव चक्रा प्रतीयन्ति मध्वाः। आवाम् दानाय ममृतीयदस्रागोरोहेण तौग्र्यो न जिव्रीः। अपः क्षोणी स च ते माहीनावाम् जूर्णो वामक्षुरम्भसो यजत्रा। नियज्जिवेदे नियुतः सुदानूपसुदाविसृजपुरन्धिम्। प्रेषद्वेषद्वातो न सूरिरामहेतदे सुव्रतो न वाजम्। पदम् सिद्धिवाञ्जलिदारः सत्यामि पन्यामहे विपनिर्हितावान्। अथा सिद्धिष्माश्विनावनिन्द्या बाधो हिष्मा वृषणामन्ति देवम्। युवाम् सिद्धिष्माश्विनावनुद्योन्विरुद्रस्य प्रस्रवणस्य सातौ। अगस्त्यो नरानृषपदस्तकाराधुनीवचिदयत्सहस्रैः। प्रयद्महेथे महिनारथस्य प्रस्वन्दायाथो मनुषो न होता। धत्तम् सूरिभ्य उदवा स्वस्यम् नासत्यादयिराजस्याम। तम् वाम् रथम् वयमद्याहुवेव स्तोमैरश्विनासुमिदाजनव्यम्। अरिष्टनेमिम् परिद्यामि यानम् विद्यामेषम् वृजनम् धीरदानम्। खलु प्रेष्ठा विषाम् राजीनामध्वर्यन्तायनिनीतो अपाम्। अयम् वाम् यज्ञो आकृतप्रशस्तिम् वसुधिति अवीताराजनानाम्। आवामश्वासस्सु च यः पयस्पावातरम् रसो दिव्यासो अत्याः। मनोजुहो वृषणो वीतपृष्ठायेन स्वराजो अश्विना वहन्तु। आवाम् रथो वनिर्न प्रवत्वान् सुप्रबन्धुरस्सु विदाय गम्याः। कृष्णस्थादा रामनसो जवीयानः पूर्वो जजतोऽधिज्ञायः। इहेह जाता समावापसीतामनेपसा तन्वा आनवभिस्वैः। जिष्णुर्वा मन्यः सुमगस्य सूरिर्दिवो अन्यः सुभगः पुत्रवोहे। प्रवान्यचेरुःकगुहो वशाम् अनोऽभिसङ्गरूपः सदनानि गम्याः। हरी अन्यस्य पीपयम् तवाजैर्मध्रारजांस्यश्विना विघोषैः। तवाम् शरद्वान् वृषभो न निषात् पूर्वीरिषस्तरति मध्वजिष्णन्। ये वैरन्यस्य पीपयम् तवाजैर्वेषन्तीरूर्ध्वा नद्यो नागोः। असर्जिवांस्तवीरावेदसागीर्बाढे अश्विना त्रेधाक्षरन्ति। उपस्तुता भवतं नाधमानं यामन्नयामन् शृणुतं भवं मे। उतस्या वां पृषतो भत्सतोगीस्त्रीबर्हिषिसदाजिबिम्बते नृन्। वृषा वां मेघो वृषणापीपाजकोर्नसेके मनुषो दशस्यन्। युवां पूषेवाश्विना पुरन्धिरग्निमुषां न जरते हविष्मान्। हुवे यद्वां वरिवस्या गृणानो विद्यामेषं वृजनं जीरदानुम्। अभूदिदं वरिणमोषु भूषता रथो वृषन्वान्मदसामनीषिणः। धियंजिन्वाधिष्ण्या विश्वलावसो दिवो नपाता सुकृते शुचिव्रता। इन्द्रतमा हि धिष्ण्या मरुत्तमा दस्रादं तिष्ठा रथ्या रथीतमा। पूर्णं रथं वहेथे मध्वाचीतं तेन दास्वां समुपयातो अश्विना। किमत्र दस्रा कृणुधः किमासाधे जनो यः कश्चिदः विर्महीयते। अतिक्रमिष्टं जुरतं पणेरसं ज्योतिर्विप्राय कृणुतं वचस्य वे। जम्भयतमभितो राजतस्सुनो हतं मृधो विरसुस्तान्यश्विना। वाचं वाचं जरितो रत्निणीं कृतमुभासं नासत्यावतं मम। इममेतं चक्रतः सिन्धुषप्लवमाः मन्वन्तं पक्षिणं तौग्र्यायकम्। येन देवत्रा मनसा निरोहतः सुपप्तनीपेतसो क्षोदसो महः। अवविद्धं तौग्र्यमप्स्वा अन्तरनारम्भणे तमसि प्रविद्धम्। चरस्रो नाभोजशलस्य जुष्टाबुदस्विभ्यामिषिताः पारयन्ति। कस्मिद्वृक्षो निष्ठितो मध्ये अन्नसोऽयन्तौग्र्यो नाधितः पर्यशस्वजत्। अन्नामृगस्य पदरोरिवारभवुदश्विनावोहतुः तद्वान्नरानासद्या मनुष्याद्यद्वां मानास उचतमवोचन्। अस्मादद्य सदसः सोम्यादा विद्यामेषं वृजनं जीरदानुम्। अय्यञ्जाथां मनसो योजवीयान् त्रिबन्धुरो वृषणायस्त्रीचक्रः। येनोपयाथः सुकृतो दुरोणं त्रिधातु नापतथो विर्नपर्णैः। सुभद्रथो वर्तते यन्नभिक्षां यत्तिष्ठाधः कृतो मन्दानो वृक्षे। वपुर्वपुष्या सजतामियं गीर्दिवो दुहित्रोषसा सजेथे। आतिष्ठतं सुवृतं यो रथो वामनो व्रतानि वर्तते हविष्मान्। येन नरानासत्येष यद्यै वर्तिर्जातस्तनजायत्मने च। मा मृगो मा भृतीरादधर्षीन्मा परिवर्तमुतमातिधत्तम्। अयं वां भागो निहित इयं गीर्दस्रा विमेवां निधयो मधूनाम्। युवां गोदामः पुरमीलो अत्रिर्दस्राहवदेव देहविष्मान्। निसन्नरिष्टामृजूये भजन्तामेहमं नासत्योपजातम्। अतारिष्मदमसस्वारमस्य प्रतिभां सोमो अश्विनावधायि। ये हयातं पथिभिर्देवजानैर्विद्यामेषं वृजनं जीरदानम्। भद्रं नो अपि वादयमनाः। हरिः ओम्। तावामद्यताव परं भूमे मोच्छञ्जामुरसिवह्निरुक्तैः। नासत्यागुहजित्सन्ता वर्यो दिवो नपाता सुदास्तराय। अस्मे ऊढुवृषणामादयेधामत्पणीर्हरतमूर्ण्यामदन्ता। श्रुतं मे अच्छोक्तिभिर्मदीनामेष्ठानराणि चेताराचकर्णैः। श्रिये पूषन्निषु कृदेव देवानासत्यावहतुं सूर्यायाः। वच्यन्ते वाङ्कगुहासु जाता युगायूर्णेव वरुणस्य भूरेः। अस्मे सावां माध्वीराजिरस्तु स्तोमं विनोदं मान्यस्य कारोः। अनुयद्वां श्रवस्या सुदानो सुवीर्याय दर्शनयो वदन्ति। एष वां सोमो अश्विनावधारिमाणेभिर्मघवानासु भृक्ति। यातं भक्तिस्तनयायत्मने चागस्त्येनासत्यामदन्ता। अतारिष्मतमसस्पारमस्य प्रतीवां सोमो अश्विनावधायि। ये हयातं पथिभिर्देवयानैर्विद्यामेहं वृजनं जीरदानम्। कतरा पूर्वा कतरा परायोः कथा जाते कवयः को विवेद। विश्वात्मना विभृतो यद्धनाम विवर्तेते अहनी चक्रियेव। भूरिन्द्वे अचरन्ती चरन्तं पद्वन्तं गर्भमपदी दधाते। नित्यं न सूनं पित्रोरुपस्थेद्या वा रक्षतं पृथिवी नो अभ्वात्। अनेहो दात्रमदीतेरनर्वं हुवे स्वर्वदवधं नमस्वत्। भद्रोदसी जनयतं चरित्रेद्या वा रक्षतं पृथिवी नो अभ्वात्। अतप्यमाने अवसामन्ती अनुष्यामरोदसी देवपुत्रे। उभे देवानामुभयेभिरह्नां द्या वा रक्षतं पृथिवी नो अभ्वात्। सङ्गच्छमाने युवती समन्ते स्वसा राजामि पित्रोरुपस्थे। अभिजिघ्रन्ति भुवनस्य नाभिं द्या वा रक्षतं पृथिवी नो अभ्वात्। उर्वी सद्मनि बृहती ऋतेन हुवे देवानामवसाजनित्री। दधाते ये अमृतं सुप्रतीके द्या वा रक्षतं पृथिवी नो अभ्वात्। उर्वी पृथ्वी बहुले दूरे अनन्ते उपब्रुवे नमसा यज्ञे अस्मिन्। दधाते ये सुभगे सुप्रतूर्ती द्या वा रक्षतं पृथिवी नो अभ्वात्। देवान् वा यच्च कृमागच्चिदागः सखायं वासनमिज्जास्पतिं वा। इयं धीर्भूया अवयानमेषां द्या वा रक्षतं पृथिवी नो अभ्वात्। उभासं दानर्यामामाविष्टामुभे मामूती अवसासचेताम्। भूरिचिदर्यः सुतास्तराजेणामदन्तयिषयमदेवाः। ऋतं दिवे ददमोजं पृथिव्याभिश्रावाय प्रथमं सुमेधाः। पातामद्याद्दुरितादभीके पिता माता च रक्षतामवोभिः। इदं द्या वा पृथिवी सत्यवस्तु पितर्मातर्यदिहो बब्रुवे माम्। भूतं देवानामभवे अवोभिर्विद्यामेषं वृजनं धीरदानम्। आनीलाभिर्विदधे सुस्वस्ति विश्वानरस्य पिता देवयेतु। अभियथा युवानो वत्सधानो विश्वं जगदभिवित्ते मनीषा। आनो विश्व आस्कागमन्तु देवा मित्रो अर्यमा वरुणः सजोषाः। भुवन्यथा नो विश्वे वृधासः करं सुषाः विदुरं न सवाः। प्रेष्ठं वो अतिथिं गृणीषेऽग्निं स्वस्तिभिस्तुर्वणिः सजोषाः। असद्यथा नो वरुणः सुकीर्तिर्षश्च वर्षदरिगोत्तः सूरिः। उपवयेषे नमसा जिगीषोषासा रक्ता सुदुघे वधेनुः। समाने अहं विमिमानो अर्कं विषुरूपे पयसि तस्मिन्नूधन्। उत नो हिर्बुद्ध्यो ओमयस्कस्य सन्नपित्युषी भवेति सिन्धुः। येन नपातमपाञ्जुनामनोजुवो वृषणोऽयं वहन्ति। ओ।